संवत्सरे षड्ऋतवः सन्ति। वसन्तः, ग्रीष्मः, वर्षा, शरद्, हेमन्तः, शिशिरः च। सर्वे ऋतवः द्विमासीयाः भवन्ति। चैत्रवैशाखयोः वसन्त ऋतुः। अस्मिन् काले प्रकृतिः नवपल्लवैः विविधैः पुष्पैः च शोभते। कोकिलानां मधुरः स्वरः च श्रूयते। ज्येष्ठ आषाढयोः ग्रीष्मः। प्रचण्डातपेन जनाः क्लान्ताः भवन्ति। शीतलजलं छायां च वाञ्छन्ति। श्रावणभाद्रपदयोः वर्षा ऋतुः। मेघाः गर्जन्ति, वर्षन्ति च। भूमिः हरितशाद्वलैः आच्छादिता भवति। आश्विनकार्तिकयोः शरत्। शरदृतौ आकाशं निर्मलं भवति। चन्द्रमाः अपि गगने रत्नवत् विराजते। मार्गशीर्षपौषयोः हेमन्तः। अस्मिन् ऋतौ शीतलवायुः वहति। जनाः ऊष्मवस्त्राणि धारयन्ति। अन्ते माघफाल्गुनयोः शिशिरः। शिशिरे अतीव शैत्यं भवति। वृक्षेभ्यः पर्णानि पतन्ति। सर्वं स्तब्धम् इव भासते। एवम् एते षड्ऋतवः निसर्गस्य चक्रं निरन्तरं परिवर्तयन्ति।